हरि ओम। अस्मे रुद्रामे हना पर्वतासो वृत्रहत्यै भरहूतौ सजोषा यशग्गो सते स्तुवते धायि पजर इन्द्रज्येष्ठा अस्मां अवन्तु देवा। रामो राजमनिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ चरणकमलेभ्यो नमः। सायं पूजनार्थे चन्दनं समर्पयामि। गन्धर्वस्त्वा विश्वावसुः परि दधातु विश्वस्यारिष्ट्यै। यजमानस्य परिधिरस्य अग्निरिळयीळितः विलेपनार्थे चन्दनं समर्पयामि। चन्दनस्योपरि अलङ्कारार्थे अक्षतान् समर्पयामि। अहीर्यवभोगैः पर्येति बाहुञ्जाया हेतिं परिबाधमानः। हस्तगनो विश्वावयुनानि विद्वान् पुमान् पुमाग्नो सम्परिपातु विश्वताः। हरिद्रां कुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। पुष्पं समर्पयामि। ओषधीः प्रतिगृह्णीत पुष्पवतीः प्रसूवरीः। अश्वा इव सजित्वरीर्वीरुधपारयिष्णवाः। ऋतुकालोद्भवपुष्पाणि समर्पयामि। सायङ्काले उपहारनैवेद्यं निवेदयामि।